श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ गणनां त्वा गणपतिं हवामहे कविं कवेन मुभमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पतान् शृण्वन्नोतिभिस्सेदसाधनम् प्रणो देवी सरस्वती वाचेभिर्वाजिनीपति धीनामभित्रयवतो गणेशाय नमः सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। सहस्रशीर्षा पुरुषः सहस्राच्च सहस्रपात् स भूमिं विश्वतो भृत्वा अत्यधिष्ठद्दशाङ्गुलम् पुरुष एवेदं सर्वं यद्भूतं यश्च भव्यम् उदामृतध्वस्य शानः यदन्नेनाधिरोहति एतावानस्य महिमा अथोऽध्यायागश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादोऽर्थोदयेत् पुरुषः आदोऽस्येहाद्भवात् पुनः तथो विश्वं विक्रामद् शासनानशनेऽभि तस्माद्विराडजायत विराजोऽधिपूरुषः सजातोऽत्यरिष्यथ पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमदन्वतः वसन्तोऽस्यासीदाज्यम् ग्रीष्महित्मः शरद्रविः सप्तास्यासन्वरितयः त्रिस्वद्धक्समिदकृताः देवायत्यज्ञन्दन्वाराः अभत्नन् पुरुषं वशं तं यज्ञं बर्हिषे प्रौक्षन् पुरुषं जातमकृतः तेन देवा अयजन्त साध्यार्षयश्च ये तस्माधिज्ञात् सर्वौदः संवृतं बृहदाज्यम् अशोकस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्यांश्च ये तस्माधिज्ञात् सर्वौदः रजः सामानि जग्जुरे छन्दागुंसि जग्जुरे तस्माद् यदस्तस्मानजायत तस्मादश्वा अजायन्त ये खेचोभयादतः गावोह जग्जुरे तस्माद्जाता अजावयः यत्पुरुषं वदतुः कथिताभ्यकल्पयन् मुखं किमस्य बाहु का ऊरुबाधा उच्चयते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य यत्त्वैश्च अभ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मघादीन्द्रस्याग्निश्च प्राणाद्वायुरजायत आभ्यामासिदन्तरिक्षम् चेष्णोऽध्यौ समवर्तत अभ्यां भूमिर्दिशस्तोत्राद् तथा लोकागम् अकल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन् यदास्ते दादा पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतिशश्चतस्रजः त्वमेवं विद्वान्नमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि सर्वाणि प्रथमान्यासन् देहनाकं महिमानस्य सन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यः सम्भूत पृथिव्यैरस आच्च विश्वकर्मणः समवर्तसादि तस्य त्वष्टावितद्रूपमेधि तत्पुरुषस्य विश्वमाचारमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान्नमृत इह भवति अन्यः पन्था विद्यते नाय प्रजापतिश्चर्तिगर्भेऽन्तः अचायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः ददति यो देवानां पुरोहितः ऊर्वो यो देवेभ्यो जातः नमोरुषाय ब्राह्मये वृषं ब्राह्मं जनयन्तः देवाग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असुन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्युः अहोरात्रे पार्श्वे
नक्षत्राणि रूपम् अश्विनौ व्याक्तम् इष्टं मनिषाणाम् अमुं मनिषाणाम् सर्वं मनिषाणाम् तच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवीर्स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगाद्वेषकम् तन्नोऽस्तु धिपते तं चतुष्पते ॐ शान्ति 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 सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान्नित्यं विश्वं नारायणगं हरिं विश्वमेवेदं पुरुषत्तद्विश्वमजीवते अधिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वं नारायणः परः नारायणपरोऽध्यात्माध्यानं नारायणः परः यस्य किञ्चित् जगत्सर्वं दृश्यते श्रूयते वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेन्तं विश्वशम्भुवम् रत्नकोशप्रदेकाशकं हृदयं चाप्यधामकम् अथोनिश्चामितस्यान्तेनाभ्याम् उपरितिष्ठते कालमालाकुलं भाति विश्वस्यायतनं महते सन्ततकं शिलापुस्तलं भत्याकोशसन्निभम् अस्यान्ते सुशिरकं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महारग्निर्विश्वार्चिर्विश्वतोमुखः सोऽग्रभग्विभजन् तिष्ठन्नाहारमजरः कविः गिरिजगोर्धमदस्याहि रश्मयस्तस्य सन्तता सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखाणीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे भवाश्वरः एवारशूकवत्तन्वे भेदाभास्वत्रिणोपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिव स हरि सेन्द्रस्रोक्षर परमेश्वराढ हृतगुं सत्यं परं ब्रह्म पुरुषं कृष्णमङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् हरिः ओं सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम् प्रथम भजूम गणपति साई प्रथम भजूम गणपति साई प्रथम भजूम गणपति साई प्रथम भजूम गणपति साई जय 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 साई जय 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 साई बुद्धिप्रदायक हे गणनायक बुद्धिप्रदायक हे गणनायक गणपति साई हे सुखदाई गणपति साई हे सुखदाई जय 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 साई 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 प्रथम भजूम गणपति साई प्रथम भजूम गणपति साई जय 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 साई बुद्धिप्रदायक हे गणनायक
सती साई कोटि प्रणाम शतकोटि प्रणाम कोटि प्रणाम शतकोटि प्रणाम हे दीननाथ साई राम हे दीननाथ साई राम हे दीननाथ साई राम तुम हो भक्तों के देवतारा शतकोटि प्रणाम सद्गुरु साई सरस्वती गुरु साई सरस्वती भजे सती भारती
गिरिधर बाला हे नंदलाला देवकी नंदन राम गोपाला गिरिधर बाला हे नंदलाला केशव माधव राम गोपाला राम गोपाला राम गोपाला श्रीधर हे साई गोपाला बंशीधर हे साई गोपाला देवकी नंदन राम गोपाला गिरिधर बाला हे नंदलाला केशव माधव राम गोपाला राम गोपाला श्याम गोपाला गिरिधर बाला हे नंदलाला हरि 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 बोलो हरि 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 बोलो हरि हरि बोल। शिरडी साई द्वार कमाई शांति राधे साई राम। साई द्वार कमाई शांति राधे साई राम। शिरडी साई द्वार कमाई शांति राधे साई राम।
शांति वासी साहिरम हरि बार हरि बोलो भगवान श्री सत्य साई बाबा जी की।